ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಧರ್ಮ ರಕ್ಷಣೆ ಮಾಡುವುದಕ್ಕಾಗಿ ಹರಿಹರ ಪುತ್ರರಾದ ಮಣಿಕಂಠ ದೇವರ ಜನನವಾಯಿತು ಹಾಗಾಗಿ ಅವರನ್ನು ಧರ್ಮಶಾಸ್ತ್ರ ಎಂದು ಕೂಡ ಕರೆಯಲಾಗುತ್ತದೆ ಇಂದು ನಾವು ಕೇಳುತ್ತಿರುವ ಧರ್ಮಶಾಸ್ತ್ರ ಅಂದರೆ ದೇವರ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಸರ್ವರೋಗ ವಾಸಿಯಾಗುತ್ತದೆ ಸರ್ವರೋಗ ಎಂದರೆ ಮಾನಸಿಕ ರೋಗ ಶಾರೀರಿಕ ರೋಗ ಮತ್ತು ಬಹುಕಾಲೀನ ರೋಗ ಜೊತೆಗೆ ಮಹಾರೋಗವು ವಾಸಿಯಾಗುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಮೊದಲು ಈ ಮಂತ್ರದ ಅರ್ಥವನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ ಎಸ್ ಧನ್ವಂತರಿ ಮಾತ ಅಂದರೆ ಯಾರ ತಾಯಿ ಧನ್ವಂತರಿಯೋ ಅಂತ ಧನ್ವಂತರಿ ಶ್ರೀ ದೇವರ ಒಂದು ರೂಪ ಮತ್ತು ಆಯುರ್ವೇದದ ದೇವರು ಅಯ್ಯಪ್ಪ ದೇವರ ತಾಯಿ ಶ್ರೀ ವಿಷ್ಣು ದೇವರ ಮೋಹಿನಿ ರೂಪ ಹಾಗಾಗಿ ಇಲ್ಲಿ ಧನ್ವಂತರಿ ದೇವರನ್ನು ಅಯ್ಯಪ್ಪ ದೇವರ ಮಾತೆ ಎಂದು ಕರೆದಿದ್ದಾರೆ ಪಿತಾದೇವೋ ಮಹೇಶ್ವರ ಅಂದರೆ ಯಾರ ತಂದೆ ಮಹೇಶ್ವರರೋ ಅಂತ ತಂ ಶಾಸ್ತಾರಂ ಅಂದರೆ ಅಂತಹ ಅಯ್ಯಪ್ಪ ದೇವರಿಗೆ ಅಥವಾ ಮಣಿಕಂಠ ದೇವರಿಗೆ ಎಂದು ಅಹಂ ವಂದೇ ಅಂದರೆ ನನ್ನ ವಂದನೆಗಳು ಅಂತ ಮಹಾರೋಗ ನಿವಾರಣಂ ಎಂದರೆ ಮಹಾರೋಗಗಳನ್ನು ನಿವಾರಿಸಿ ಅಂತ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಕೃಷ್ಣ ಪಿಂಗಾಕ್ಷದಲ್ಲಿ ಪಿಂಗ ಎಂದರೇನು ಅಂತ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಬಿ ಕಂದುಬಣ್ಣ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ ಧನ್ವಂತರಿ ದೇವರ ಕೈಯಲ್ಲಿ ಏನಿದೆ ಎ ಬಿಲ್ಲು ಬಿ ಬಾಣ ಸಿ ಅಮೃತ ಕಲಶ ಡಿ ಗದೆ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಧರ್ಮಶಾಸ್ತ್ರ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳೋಣ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಧರ್ಮಶಾಸ್ತ್ರಾರಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸೊಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಕ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಯಸ್ಯ ಧನ್ವಂತರಿ ಮಾತಾ ಪಿತಾ ದೇವೋ ಮಹೇಶ್ವರ ತಂ ಅಹಂ ವಂದೇ ಮಹಾರೋಗ ಯಸ್ಯ ಧನ್ವಂತರಿ ಮಾತಾ ಪಿತಾ ದೇವೋ ಮಹೇಶ್ವರ तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य दन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य दन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य दन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य दन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य दन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य दन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य दन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य दन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरि माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तार वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य दन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम् यस्य धन्वन्तरी माता पिता देवो महेश्वरः तं शास्तारम् अहं वन्दे महारोगनिवारणम्